पारस्य सूक्तम् पारस्यसूक्तेन एव वर्णितमस्ति। श्रुति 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 स्मृति इति भगवत् ज्ञात्वेन तदेकस्मिन् न्यस्तवरा श्री वैष्णवः खलु फलाभिः सन्धिरहित तेन स्वानुरूपाणि कर्माणि दृश्यते। स्वाध्यायो ध्येतव्यः ब्राह्मणेन निष्कारणं षडंग वेदो अध्ययो जयश्च। ब्राह्मण कृते निष्कर्म पूर्वक षडंग वेदस्य षडंग व्याकरणात् इति श्रुतिवचनात् ब्राह्मणानां फलाभिः सन्ध्याख्येन स्वाध्यायात् अध्ययनं महत्त्वं च कर्तव्यं न प्रीति तद् गुणकर्मानुष्ठानं च सूतरां विधयति तु सिद्ध्यमेव। स्वाध्याय अध्ययनमपि कदा कर्तव्यमिति तत्र तत्र कृतिषु स्मृतमेव। तद् ब्राह्मणत्वेन वेदाश्च तस्य विहितं जो उपनयनादि सत्रे जातपूज्यादिति कर्तव्यः इति शास्त्रानुवचनात् अनुगमनं। ततः अद्य पवित्र श्रावणमासस्य पूर्णिमावसरे सर्वेपि वैदिकविद्वांसः कृते प्रणम्य कृत्वा उपाकर्म किम् उपाकर्म इति भगवद्भिः ततः ऋषिमुन्यादिभिः आदौ स्नानविधि विहितावश्यक शौचम् आचान्तो धौतदन्तकः मुख प्रक्षालनादीनि कृत्वा स्नानं समाचरेत्। ततः सर्वेपि स्नान कर्तव्य स्नानादि पूर्वादि स्नानादि नित्यकर्माणि कृत्वा पुनर्विशेष स्नानार्थम् अद्य जो स्नानं तद् विशेष स्नानं पुनर्विशेष स्नानार्थं स्नाने समास निवादाय गुरुशिष्याः इति परम्परानुध्यायी तीर्थतलायं वा शुद्धतलार्थं गत्वा मनसा तीर्थराजं ध्यात्वा ओं तीर्थराजाय नमः सर्वे ओं तीर्थराजाय नमः इति उच्चारणीय इति उच्चारयन् दण्डवत् प्रणम्य आचम्य क्रीडाचम्य ओं केशवाय नमः ओं नारायणाय नमः ओं माधवाय नमः अस्तु प्रख्याल्य ऋषिकेशाय नमो नमः। अतः इति प्राणायाम समस्ते ओंकारस्य परमात्मा कृष्णाभ्यामिनां प्रजापति ऋषि गायत्री छन्दः मांसि अग्निवाय सूर्यो देवता तत्सवितुर्वै विश्वामित्र ऋषि गायत्री छन्दः सविता देवता आपज्योतिर्ति प्रजापति ऋषि यत्र छन्दः ब्रह्मणादिवाय सूर्यो देवता प्राणायामे योगः। अस्तु प्रक्षाल्यः पवित्रिधारणम्। ओम